इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं। न इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किंचित् सौमुत्रे च मानवः। वेदांतको ब्राह्मण स्यात् क्षत्रियो विजयी भवेत् वैश्यो सन समृद्ध स्यात् क्षुद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् अर्थार्थीर्चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजाति प्राप्नुयात् प्रजां भक्तिमान्यः सदोत्थाय शुचि शुचिर्दद्गतमानसः सहस्रं वासुदेवस्य नाम्नां मे तत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेय प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो धृतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गानतितरस्तांशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवमधीयान श्रद्धा भक्ति समन्वितः युज्येतात्मसुखं शान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यन् न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौस्तचन्द्रार्कनक्षत्रा खन्दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षमम् जगद्वंशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमं परिकल्पते आचार्य प्रभो धर्मो धर्मस्य प्रभुरुच्यतः ऋषुः पितरो देवा महाभूतानि धातवः जंगमा जंगमं चेन्दै जगन्नारायणोद्भवम् योगो ज्ञान तथा सांख्यं विद्यांशस्ति शिल्पदादिकर्म च वेदांशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः त्रिलोकाव्याप्य भूतात्मा भुङ्गते विश्वभुग्विवः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्ध इच्छेत् पुरुषः श्रेय प्राप्तुं सुखानि च
विश्वेश्वरमजं देवं जगतः प्रभवाप्ययम् भजन्ति ये पुष्कराक्षन् न ते यान्ति पराभवम् विश्वेश्वरमजं देवं जगतः प्रभवाप्ययम् भजन्ति ये पुष्कराक्षन् न ते यान्ति पराभवम् ॐ तत्सदिति श्रीमहाभारते शतसाहस्रयां संहितायां सैन्यासिक्यामानुशासनिके मनुके पर्वणि भीष्म युधिष्ठिर संवादे श्री विष्णोर्दिव्य सहस्रनाम स्तोत्रम् हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत् श्री कृष्णार्पणमस्तु योगेशं सचितानन्दं वासुदेवं व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरु कृष्णं वन्दे जगद्गुरुम्। आज अभ्यास कृष्णार्पणमस्तु।